जय श्रीमद् श्रीमद्भगवद्गी गीता अध्याय वा भक्ति ओम श्री परमात्मने पर नम गीता अथ द्वादश्याय अर्जुन उवाच एव सततयुक्ताये ये भक्तासते ये चाप्यक्षरमौ व्यक्तन् तेषां के योगवित्तमाः श्रीभगवानुवाच मय्यावेश्य मनो ये मा नित्ययुक्ता उपासते श्रद्धया परयोपेतास्ते मे युक्ततमा मताः ये त्वक्षरमनिर्देश्यम् अव्यक्तं पर्युपासते गम सर्वत्र गमचिन्त्यञ्च कूटस्थमचलन्ध्रुवं सन्नियमेन्द्रियग्रामं सर्वत्र समबुद्धयः ते प्राप्नुवन्ति मामेव सर्वभूतहिते रताः क्लेशोऽधिकतरस्तेषाम् अव्यक्तासक्तचेतसाम् अव्यक्ता हि गतिर्दुःखन् देहवद्भिरवाप्यते ये तु सर्वाणि कर्माणि मयि सन्न्यस्य मत्पराः अनन्येनैव योगेन बान्ध्यायन्त उपासते तेषामहं समुद्धर्ता मृत्युसंसारसागरात्

मामिच्छाप्तुं धनञ्जय अभ्यासेप्य समर्थोऽसि मत्कर्म परमो भव मदर्थमपि कर्माणि कुर्वन् सिद्धिमवाप्स्यसि अथैतदप्यशक्तोऽसि कर्तुं मद्योगमाश्रितः सर्वकर्मफलत्यागन् ततः श्रेयो हि ज्ञानमभ्यासात् ज्ञानाद्ध्यानो विशिष्यते ध्यानात् कर्मफलत्यागस्त्यागाच्छान्तिरनन्तरम् अद्वेष्टा सर्वभूतानां मैत्रः करुण एव च निर्ममो निरहङ्कारस् समदुःखसुखक्षमी संतुष्ट सतत योगी यतात्मा दृढ़ निश्चय मय्यर्पित मनो बुद्धि यो मद्भक्त समे प्रिय लोको लोकान्नोजते चय हर्षाष भयोद्वेग मुक्त यस अनपेक्ष शुचिर्दक्ष उदासीनो गतो व्यथः सर्वारम्भपरित्यागी यो मद्भक्तः स मे प्रियः यो न रुष्यति न द्वेष्टि न शोचति न काङ्क्षति भक्तिमान्यः मे प्रियः समशत्रौ च मित्रे च तथामानापमानयोः शीतोष्णसुखदुःखेषु समस्सङ्गविवर्जितः तुल्यनिन्दास्तु सन्तुष्टो येन केनचित् अनिकेतस्थिरमतिर् भक्तिमान मे प्रियो नरहा ये तु धर्म्यां रुतमिदे यथोक्तम पर्युपासते श्रद्धाना मत परमा भक्तास्ते तीव्रमें प्रिया हा ओम तस्सदित्य श्रीमद् भागवत गीता ब्रह्म विद्यायां शास्त्रेश श्री कृष्णार्जुन संवाद भक्ति नाम श्याय ओम श्री कृष्णार्पणमस्तु जय श्री कृष्ण